राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मूकानामपि कुर्वती सुरधुनीर्निकाशवाग्वैभवं श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सतां एका पुण्यपरम्परा पशुपतेः आकारिणी राजते जाता शीतलशैलतः सुकृतीनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीम्नि कापि तटिनी कारुण्यपाथो मयि परामृतझरिप्लुता जयति नित्यमन्दश्चरी भुवामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहम् अहं मतिः मनसि भातु माहेश्वरी चराचरजगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दशदिशां निशाकर्मयीं परां सततसन्मयीं मनसि चिन्मयीं शीलये भवाम्भोधौ नौकां जडिमविपिने पावकशिखाम् अमर्त्येन्द्रादीनाम् अधिमुकुटमुत्तंसकलिकां जगत्तापे ज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्याः मनसि कलये पादयुगळीम् परा विद्या हृद्या श्रितमदनविद्या मरकतप्रभानीला लीला परवशितशूलायुधमनाः तमः पूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे समरविजयकोटि साधकानन्दधाटी मृदुगुणपरिपेटी मुख्यकादम्बवाटी मुनिनुतपरिपाटी मोहिता जाण्डकोटी परमशिववधूटी पातु मां कामकोटी यस्या वाटी हृदयकमलं कौसुमीयोगभाजां यस्याः पीठी सततशिशिराशिखरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन् मौळिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् काङ्क्षितानि कुण्डलिकुमारिकुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षि गुरुमूर्ते त्वां नमामि कामाक्षि गुरुमूर्ते त्वां नमामि कामाक्षि गुरुमूर्ते त्वां नमामि कामाक्षि अभिधाकृतिर्भिधाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् अन्तरपि बहिरपि त्वं जन्तुततेः अन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानम् गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत्परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवद्ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये जपालक्ष्मी शोणका जनितपरमज्ञाननळिनी विकासव्यासङ्गः विफलितजगज्जाड्यगरिमा मनःपूर्वाद्रिं मे तिलकयतु कामाक्षि तरसा तमस्काण्डद्रोही तव चरणपाथो जरमणः वरीवर्तुस्थे मा त्वयि मम गिरां देवि मनसः नरीनर्तुप्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा
नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां द्रढयन् नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः। अत्यन्तशीतलम् अतन्द्रयतु क्षणार्धम् अस्तोकविभ्रमम् अनङ्गविलासकन्दम् अल्पस्मितादृतम् अपारकृपाप्रवाहम् अक्षिप्ररोहम् अचिरान्मयि कामकोटि। कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलितविभ्रमशङ्कराय आलोकनाय तव भक्तशिवङ्कराय मातर्नमोऽस्तु परतन्त्रितशङ्कराय। संसारघर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति। बाणेन पुष्पधनुषः परिकल्प्यमानत्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशः तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम्। अज्ञातभक्तिरसम् अप्रसरद्विवेकम् अत्यन्तगर्वम् अनधीतसमस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतं च मुक्तेः कामाक्षि नैव तव काङ्क्षति दृष्टिपातः। इन्धाने भवभीतिहोत्र निवहे कर्मौघ चण्डानिलप्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातः मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिगणैः शैशिर्यलीलाकरैः। कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैः मृणालवलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ्मम तापशान्तिविधये किं देवि मन्दायते। चेतः शीतलयन्तु नः पशुपतेरानन्दजीवातवः नम्राणां नयनाध्वसीमसु शरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकरखलीकारे तुषारोत्कराः कामाक्षि स्मरकीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः। सूतिः श्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरी रसस्य लहरी कारुण्यपाथोनिधेः वाटी काचन कौसुमी मधुरिमस्वाराज्य लक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी। क्रीडालोलकृपा सरोरुहमुखी सौधाङ्गणेभ्यः कविश्रेणी वाक्परिपाटिकामृतझरी सूक्तिगृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसितज्योतिष्गणेभ्यो नमः। कवित्वश्री मिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नളിनमसृणौ शोणकिरणौ मुनीन्द्राणाम् अन्तःकरणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्याः दुरितहरणौ नौमि चरणौ। परस्मात् सर्वस्मादपि च परयोः मुक्तिकरयोः नखश्रीभिः ज्योत्स्नाकलिततुलयोः ताम्रतलयोः निलीये कामाक्ष्याः निगमनुतयोः नाकिनतयोः निरस्तप्रोन्मीलन् नളിनमदयोरेव पदयोः।
रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नखरुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां कामाक्षि सततं नमस्ते पादाभ्यां नളിनमृदुलाभ्यां गिरिसुते यशस्सु ते मातः मधुरकवितां पक्ष्मलयते श्रियं धत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति किं कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परीपाकं धत्ते परिमलवती सूक्तिनळिनी।